श्रीमन्नारायणीयं दशकं 73 भगवतः मथुरापुरयात्रा। निशम्य तावतयानवार्तां वृषमार्ता पशुपालबालिकास्ताः किमिदं कथं न्वितीमाः समवेता परिदेवितान्यकुर्वन्। करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः बत नः किमुदैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः। चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुच सखायमेकम्। अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये धृतमित्याश्वसिता वधूरकार्षीः। सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिता विरीक्ष्यमाणः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः। अनसा बहुलेन वल्लभानां मनसा चानुगतोत्तवल्लभानां वनमार्तमृगं विषण्णवृक्षं समतीतो यमुनातटीमयासीः। नियमाय निमज्जवारिणि त्वाम् अभिवीक्ष्यातरतीपि गान्धिनेयः विवशो जनि किन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात्। पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धोघपरीतमालुलोके। स तदा परमात्मसौख्यसिन्धौ विनिमग्न प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वाम्। किमु शीतलिमा महाञ्जलेयत् पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वम्। नारायण अखिलगुरो भगवान् नमस्ते।